चरणकमलेभ्यो नमः। हरिः ॐ। स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु प्रकटस्वा मरुतः पुष्णिमातरः शुभं यवानो विदते कुजग्नयः अग्निर्जुह्वा मनवा सुरक्षसो विश्वेन देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुष्टवागुं तस्तनोभिर्वसेमहि देवैतन्यदायुः शतमिन्न शरदो अन्ते देवा यत्र नक्षत्राजरसन्तनूनां पुत्रासु यत्र पितरो भवन्ति मानो मध्यारिक्तायुर्गन्तो आदित्यद्योरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्राः विश्वे देवा अदितिः पञ्चजना आदित्यजातमदित्यजनित्वम् द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोकदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवा शान्तिः ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्ति सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु शं नः कुरु प्रजाभ्यो भयं नः पशुभ्यः सुशान्तिर्भवतु सर्वारिष्ठ सुशान्तिर्भवतु। सर्वेभ्यो नमो नमः। धन्यवादः भ्राता। नमो नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्ध्यर्थवतु मे सदा। मातुः सरस्वत्याः कृपाप्रसादं प्राप्तुं सरस्वती वन्दनायै अधुना अहं सोनं भगिनीम् आह्वयामि। कृपया सरस्वती वन्दनां प्रस्तौतु इति सोनं भगिनी। नमो नमः महोदय। या कुन्देन्दुतुषारे हारिधवेला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्म विचार सारे परमां आद्यां जगद्व्यापिनी वीणा पुस्तकधारिणीं भयदां जाड्यान्धकारापहां हस्ते स्फटिकमालिकां विदधती पद्मासने संस्थिता वन्दे तां परमेश्वरीं भगवती बुद्धिप्रदा शारदां बुद्धिप्रदां शारदां बुद्धिप्रदां शारदां। नमो नमः सर्वेभ्यः। उत्तमं। शारदा वन्दनां कर्तुं सादरं धन्यवादः भगिनी।
भाषा प्रसारण धर्मलीनम अलौकिकम बुधभावितम अस्माकं प्रियम् उत्तरप्रदेश संस्कृत संस्थानम् तस्य वन्दनायै अहं ज्योत्सना कुलकर्णी भगिनीम् आह्वयामि। कृपया संस्थान गीतिकां प्रस्तौतु भगिनी ज्योत्सना भगिनी। नमो नमः सर्वेभ्यः। संस्थान गीतिका। सार भार विचारहारं राहयत् प्रतिफलमलं निज संस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलम् ऋषिमुनिमहापुरुषादिभूषित संस्कृतं जनयत् श्रुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् वसुधादिकविकमनीयरचनासारकं गुणिमन्दिरम् भवभूति पञ्चमवेद भारत भावो भावना चन्दिरम् कवि कालिदास कलाकलापं दर्शयत् कवि संश्रितं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् प्राकृतकवित्वविकासकं मृदुपालिकाव्यविभावकम् पुरुषार्थपथसंसर्जकं प्रादेशिकं गुरुदर्शकम् भाषाप्रसारणधर्मलीनमलौकिकं बुधभावितम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् योगप्रयोगपुरोहितादिसुराष्ट्रवैभवरक्षकम् निद्रानिमीलितचक्षुषां द्रुतमेव नेत्रविमोचकम् साहित्यदर्शनमूलभित्तिनवीनकविगुणशोधकम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम्। जयतु भारतम जयतु संस्कृतम। नमो नमः। धन्यवाद। धन्यवाद ज्योत्सना भगिनी। औशोभनम। प्रणतिभावैः व्याहरामः स्वागतं शुभवन्दनम्। अधुना समागतानां स्वागतं कर्तुं संस्थानस्य प्रशिक्षिकां डॉक्टर श्वेता वरणवाल महोदयाम् आकारयामि। श्वेता भगिनी। सोनम महोदयायाः स्वागतगीतम्। हाँ, पूर्वमेव सोनम गोस्वामी। अस्तु अस्तु तर्हि अधुना स्वागतगीतार्थम् अहं सोनम गोस्वामी भगिनीम् आवाहयामि। कृपया आगच्छतु। स्वागतगीतं प्रस्तौतु इति। नमो नमः सर्वेभ्यः। प्रणतिभावै व्याहरामः स्वागतं शुभवन्दनम्। प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम्। शब्दपुष्पैराचरामः शब्दपुष्पैराचरामः श्रीमतामभिनन्दनम्। प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम्। भवन्तो निरतः सदा सुरभारती समुपासने
भवन्तो निरतः सदा सुरभारती समुपासने अमृत कामारता वाङ्मय पयः सागर मंथने अमृत कामारता वाङ्मय पयः सागर मंथने दर्शनं भवतां किमपि पुण्योदयस्य निदर्शनम् प्रणति भावैर्व्याहरामः स्वागतं शुभवन्दनम् अतिथिदेवा वयं हृदयं सभाजनपात्रं विधाय अतिथिदेवा वयं हृदयं सभाजनपात्रं विधाय प्रीतिकुम्कुम अक्षतै भावै समं तस्मिन् निधाय प्रीतिकुम्कुम अक्षतै भावै समं तस्मिन् निधाय नयनदीपै वयं कुर्मो मतिमतां प्रणति भावैर्व्याहरामः स्वागतं शुभवन्दनम् यथा ज्योतिष्मती जाता निशा शशिना शोभते यथा ज्योतिष्मती जाता निशा शशिना शोभते भवद्भिर्विहिता तथा धन्या सभेयममोदते भवद्भिर्विहिता तथा धन्या सभेयममोदते उपकृता कुरुते सतां भवतां हि गुणगण कीर्तनम् उपकृता कुरुते सतां भवतां हि गुणगण कीर्तनम् प्रणति भावैर्व्याहरामः स्वागतं शुभवन्दनम् भावैर्व्याहरामः स्वागतं शुभवन्दनम् धन्यवादः धन्यवादः सोनम भगिनी। अधुना समागतानां मुख्य अतिथेः स्वागतं कर्तुं संस्थानस्य प्रशिक्षिकां डॉक्टर श्वेता महोदयाम् आकारयामि। कृपया आगच्छतु भगिनी, स्वागतं। धन्यवादः महोदयाय अवसरं प्रदानाय। कञ्जाक्षं करकङ्कणं स्मितमुखं वंशीकरं बालकं गोपानां वनिताशतैः परिवृतं रासोत्सवोल्लासिनम् लीलानर्तन कौतुकं हरिहरा ब्रह्मादिदेवार्चितम् श्रीमन्मन्मथमन्मथं बत कदा द्रक्ष्याम्यहं चक्षुषा द्रक्ष्याम्यहं चक्षुषा। ओम परमात्मने नमः। नमो नमः सर्वेभ्यः। उत्तर प्रदेश संस्कृत संस्थान द्वारा भाषा विभाग उत्तर प्रदेश द्वारा च संचाल्यमानायाः ऑनलाइन संस्कृत भाषा शिक्षण कक्षायाः एतस्मिन् प्रेरणा सत्रे मुख्य वक्तृत्वेन अतिथित्वेन च समागतानां
डॉक्टर युवराज भट्टराई महोदयानां मम पक्षतः उत्तरप्रदेश संस्कृत संस्थान पक्षतश्च हार्दं स्वागतम् अभिनन्दनं च। इमे महोदयाः इमे महोदयाः समुवाप्त साहित्य अकादमी युव पुरस्काराः, समाजसेवी रूपेण च समाजसेवी, संस्कृत युव कवि, संस्कृत शिक्षक, पत्रकार, चिन्तक रूपेण च कार्यरताः सन्ति। महोदयानां पारंपरिक संस्कृताध्ययनं श्री लाल बहादुर शास्त्रीय संस्कृत विद्यापीठतः तथा आधुनिक संस्कृताध्ययनं दिल्ली विश्वविद्यालयतः वर्तेते। पाणिनि व्याकरण में द्वित्व प्रकरण एक अध्ययन एतद् विषयम् अधिकृत्य महोदयानां एम्फिल वर्तते, तथा च आचार्य भर्तृहरि विरचित वाक्यपदीय ग्रंथाधारितं शोध कार्यमपि महोदयैः कृतम्। महोदयानां बहूनि शोधपत्राणि आलेखाः च प्रस्तुताः प्रकाशिताश्च, येषां विषयाः भाषा विज्ञानं, दर्शनशास्त्रं, धर्मशास्त्रम् इत्यादयः आसन्। एका उक्तिः वर्तते, इदानीं मया स्मर्यते, नरत्वं दुर्लभं लोके विद्या तत्र सुदुर्लभा, कवित्वं दुर्लभं तत्र शक्तिस्तत्र सुदुर्लभा इति। अस्मिन् लोके कवित्वं दुर्लभम् उक्तमासीत्। तत्रैव महोदयैः विविध छन्दसु विविध विषयेषु च काव्यरचनाः कृताः। महोदयानां काव्यसङ्ग्रहद्वयं वर्तते। प्रथमं वाग्विलासिनी, द्वितीयं च मनोनुरञ्जिनी इति। तृतीयं बालसाहित्याधारितं तनीयसी इति रचना वर्तते। ब्रूवते हि फलेन साधो न तु कंठेन निजोपयोगिता। महोदयानां काव्यप्रतिभायाः प्रशंसा प्राक् राज्यसभा सांसद डॉक्टर कर्ण सिंह महोदयैः श्रीमती स्मृति ईरानी महोदयाभिश्च कृता। पंडितराज जगन्नाथ कृत गंगालहर्याः भाषानुवादः महोदयैः नेपाली भाषया कृतः। बहुषु विद्यालयेषु महाविद्यालयेषु च काव्यपाठाय आमन्त्रिताः इमे महोदयाः। महोदयानां परिचयः जनमानस संस्कृत भावना जागरणाय, संस्कृत भाषा रुचिवर्धनाय, संस्कृत चेतना जागरणाय, समाज सेवायै एव वर्तते। साम्प्रतं संस्कृत पत्रकारिता, योग, आयुर्वेद, प्राच्य विद्या संवर्धनान् राष्ट्रीय संस्था स्वस्ति वाचनम् इत्यत्र उपाध्यक्ष रूपेण सेवां कुर्वतः सन्ति इमे महोदयाः। संस्कृतन्यूज.com इत्यत्र, संस्कृतवार्ता.com इत्यत्रपि सह संस्थापक, प्रधान संपादक, वार्ताहराः सन्ति इमे महोदयाः। महोदयानां पुनश्च एकवारम् अस्मिन् प्रेरणा सत्रे हार्दं स्वागतम् अभिनन्दनं च। स्वागतस्य एतस्मिन्नेव क्रमे उत्तर प्रदेश संस्कृत संस्थानस्य निदेशकः श्री विनय श्रीवास्तव महोदयानां, प्रशासनाधिकारी श्री जितेंद्र महोदयानां, पर्यवेक्षक श्री भगवान चौहान महोदयानां, प्रशिक्षण समन्वयक श्री धीरज मैठाणी महोदयानां, श्री दिव्यरंजन महोदयानां, सुश्री राधा महोदयानां च हार्दं स्वागतम् अभिनन्दनं च। एतस्मिन्नेव क्रमे अस्यां योजनायां संलग्नानां सर्वेषां प्रशिक्षकाणां, प्राणभूत प्रशिक्षूणां तथा च अत्र उपस्थितानां सर्वेषां संस्कृत भाषानुरागिणां एतस्मिन् प्रेरणा सत्रे हार्दं स्वागतम् अभिनन्दनं च। येन माध्यमेन एतादृशं सत्रं प्राप्तं तदुत्तर प्रदेश संस्कृत संस्थान विषये किञ्चित् विवक्ष्यामि। उत्तर प्रदेश संस्कृत संस्थान द्वारा बहव्यः योजनाः सञ्चाल्यन्ते, यथा पौरोहित्य, ज्योतिष, योग, संस्कृत भाषा शिक्षण इत्यादयः। उत्तर प्रदेश संस्कृत संस्थान द्वारा लोक सेवा आयोगस्य कृते अपि निःशुल्कं सज्जता कार्यते।
संस्थानेन अनेन इयं संस्कृतभाषा शिक्षणयोजना प्रायशः 6 वर्षेभ्यः सञ्चाल्यमाना अस्ति। एतस्यां योजनायां विविध वयस् प्रान्त क्षेत्र देशीयाः प्रशिक्षकाः प्रतिभागं कृतवन्तः, प्रमाणपत्रं च लब्धवन्तः। उक्तिः वर्तते, क्षिप्रम् अक्रियमाणस्य कालः पिबति तद्रसम्। अतः अहं स्ववाणीम् अत्रैव विरमामि। भवतां सर्वेषां पुनश्च एकवारम् अस्मिन् प्रेरणासत्रे हार्दं स्वागतम् अभिनन्दनं च। धन्यवादाः। सविता महोदय, भवत्याः माइक् म्यूट् अस्ति। माइक म्यूट अस्ति सविता महोदय। अस्तु, ओम धन्यवादः भगिनी। हाँ, कार्यक्रमम् अग्रे नेतुं वयम् अनुभवकथनाय अधुना अहं लीला अंबारखाने महोदयां निवेदयामि, कृपया स्वस्य शिक्षणगतं कक्षागतम् अनुभवं वदन्तु इति। भगिनी। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तरैर्वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यश्चान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः, देवाय तस्मै नमः। सर्वेभ्यो नमो नमः। मम नाम लीला अंबारखाने। अहं मध्यप्रदेशे सुजानपुरनगरे वसामि। इदानीम् अहं मम संस्कृतकक्षायाः कृते अल्पशब्दाः वक्तुम् इच्छामि। उत्तर प्रदेश संस्कृत संभाषण शिक्षण संस्थान अंतर्गत उत्तर प्रदेश संस्कृत संभाषण शिक्षण संस्थाया अंतर्गत अत्र तत्र सर्वत्र संपूर्ण भारतवर्षे संस्कृत कक्षायाः चलन्ति। आधुनिक शिक्षण व्यवस्था भिन्ना अस्ति। इदानीं संस्कृत कक्षा अन्तर्जालेन माध्यमेन प्रचलन्ति। अतः मम सदृश सर्वाः छात्राः छात्राः निःशुल्क स्वस्य गृहतः कक्षां पठितुं शक्नुवन्ति। इतः पूर्वम् अहं संस्कृतेन श्लोकाः स्तोत्राणि च पठितवती, किन्तु सम्यक्तया अर्थं न जानाति स्म। न शिवाय नमः, सरस्वत्यै नमः एतस्य भेदः न जानामि स्म। रामरक्षा कण्ठस्थ अस्ति, किन्तु दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा अवपुश्चात् पुरस्तात् अवोत्तरात् सर्वान् दिक्निर्देशनानि षष्ठी विभक्ति अतः अवगतवती। तथैव प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् इति पुराणप्रत्ययः। तथा एवं ज्ञात्वा महादेवी यथा योग्यं तथा कुरु। इदानीम् एतस्याः बहवः शब्दाः अर्थेन सह इदानीम् अहं ज्ञातुं शक्नोमि स्म। मम कक्षायां छात्रछात्राः आनन्देन पठन्ति। कक्षायां बालकः बालिकाः तरुणः वृद्धाः अपि पठन्ति। कक्षायाः वातावरणं शान्तिप्रदं भवति। कक्षा मध्ये समानता अस्ति, उच्च नीच भावः तत्र नास्ति। बहु सम्यक्तया सन्तोषेण सर्वे शिक्षकाः पाठयन्ति।
यथा ऋषिकेश महोदयः अरुण महोदयः अभ्यासं कुरुतः तथा अहं न करोमि। यद्यपि अहं प्रयासं करोमि तथापि सम्भाषणं सम्यक्तया कर्तुं न शक्नोमि। मम सखी पृच्छति किमर्थं संस्कृत पठसि? अहम् अवदं संस्कृतभाषावदनेन मम प्राणवायुः कोशे सम्यक् कार्यं कुरुतः। मम उच्चारणस्थानं वाचा अपि स्पष्टा भवति। मम आत्मविश्वासः वर्धते, आनन्दः जायते। संस्कृत पठित्वा जनाः सात्विकाः भवन्ति। अस्याः भाषायाः उपयोगिता अहं जानामि स्म। एषा भाषा एका चिकित्सा अपि अस्ति। अतः अहं वारं संस्कृतकक्षा पठितवती, पठामि, अग्रे पठिष्यामि। अस्माभिः संस्कृत संभाषणं करणीयम्। अस्माभिः संस्कृत वार्ताः दूरवाण्या संस्कृत वार्ताः श्रवणीया। अस्माभिः संस्कृत वृत्तपत्रः पठनीयः। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्। अनुभवं वक्तुं लीला भगिन्याय अधुना धन्यवादं करोमि अहम्। अग्रे किमस्ति? अनुभवेन अनुभूतिः तया च छिन्नः संशयः। अतः पुनः अहं कक्षागतम् अनुभवम् एव वक्तुम् अधुना श्रीमन्तं विनोद कुमार महोदयम् आह्वयामि। विनोद कुमार महोदय। ओम श्री परमात्मने नमः। अद्य वैशाख मासस्य कृष्णपक्षस्य चतुर्थी दिवसः अस्ति। द्विसहस्र संवत्सरे प्रातः अहं विनोद कुमार वत्स वरिष्ठ नागरिक अत्र प्रेरणा सत्रे सर्वान् अभिवादित्वा मम संबोधनम् आरम्भं करोमि। महोदय, बाल्यकालात् एव मम हृदये केचन प्रश्नाः आसन्। कदाचित् मम उत्तरं ज्ञातुं प्रयतितवान्, परन्तु अद्यापि उत्तरं न प्राप्तवान्। केषाञ्चन मित्राणाम् अपि एते प्रश्नाः सन्ति। मित्राणि न कश्चित् अकारणं कुत्रापि आगच्छति गच्छति च। अहमपि सवार्थस्य यथा उत्तरं ज्ञातुं पूर्ते अत्र आगतः अस्मि। मम केचन प्रश्नाः सन्ति। मम प्रथम प्रश्नः अस्ति यत् अहं को अस्मि। द्वितीय प्रश्नम् अस्ति यत् अहं कुतः आगतः। मम तृतीय प्रश्नम् अस्ति किमर्थम् अहं पृथ्व्याम् आगतः। चतुर्थ प्रश्नः अस्ति मनुष्य शरीरं हित्वा कानि कर्माणि कर्तव्यानि, कानि कर्माणि न कर्तव्यानि। पंचम प्रश्नः अस्ति लोके मम कः। षष्ठ्यान्तिम च प्रश्नः अस्ति यत् एतत् मानव शरीरं त्यक्त्वा अहं कुत्र गमिष्यामि। महोदय, प्रथम प्रश्नस्य उत्तरं किमपि अहं जानामि। अहं न अयं देहे, अहम् अस्मिन् शरीरे वसन् आत्मा अस्मि इति। अन्य प्रश्नानाम् उत्तरं न जानामि। यदा अहं मम ज्ञातिभ्यः एतेषां प्रश्नानाम् उत्तराणि अन्वेष्टुं प्रयत्नं कृतवान् तदा ते माम् अवदन् एतेषां प्रश्नानाम् उत्तराणि श्रीमद्भगवद्गीतायां भवन्तः प्राप्नुवन्ति। अस्य कारणात् अहम् उत्तर प्रदेश संस्कृत संवाद वर्गम् आगतः। अत्र च कक्षायाम् अस्मान् संस्कृत व्याकरणस्य नूतनानि सूत्राणि यथा शब्दरूपा धातु च तेषां रूपाणि प्रत्यय माहेश्वर सूत्र संधि पठितवान्। अस्माकं शिक्षिकाः अस्मान् बहु सम्यक् पाठयति। प्रतिदिनं कक्षायान्ते सा प्रश्नान् प्रश्तुम् अवसरं ददाति। अपि च सा प्रश्नानाम्
उत्तरम अति सौहार्द पूर्णया ददाति। अत्र कक्षा संख्यां शिक्षा अनुशासनं च सर्वोत्तम अस्ति। महोदय, एतासां प्रश्नानाम् उत्तराणि कुतः प्राप्तुं शक्नोमि इति महोदयभ्यः प्रार्थयामि तथा मां मार्गदर्शनं कर्तुं प्रार्थयामि। एते वचनः सर्वे संस्कृताभ्यामकारिणः अध्यापिका महोदय, मुख्यातिथि च महोदय, अन्येभ्यः मित्रेभ्यः धन्यवाद ददामि। जयतु देवनागरी संस्कृत, भारत माता जयतु, उत्तर प्रदेश संस्कृत संस्थान जयतु, तथा च भारतस्य प्रत्येकस्मिन् गृहे संस्कृत भाषायाः दीपस्य एषः प्रकाशः प्रज्वलितः भवेत्। अस्माभिः सर्वेपि भारतीय ज्ञाता संस्कृता च भवेयुः। विश्वस्य महती कर्तुं कार्यं कुर्मः। नमस्कार। धन्यवादः महोदय। अस्मिन्नेव क्रमे अग्रे अधुना क्रमः आगतः यत् दिव्य संस्कृति रक्षणार्थं तत्परा भवने भ्रमन्तः तादृशं स्वमार्गदर्शनेन यः अस्मान् अद्य बोधयति शास्त्रानुशीलं संस्कृत युवकविं डॉक्टर युवराज भट्टराई महोदयं प्रार्थयामि। अधुना कृपया अस्मान् उद्बोधयन्तु। श्रीमन् युवराज भट्टराई महोदय। ओम हयग्रीव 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 इति उपदेत् तस्य निस्तरते वाणी जह्नु कन्या प्रवाहवत्। साध्यक्षं सदनं प्रणमामि। उत्तर प्रदेशस्य भाषा विभागान्तर्वर्ती संस्थानं लक्ष्मणपुरस्थं उत्तर प्रदेश संस्कृत संस्थानं यच्च संस्कृत शिक्षण कक्षानाम् अंतर्गतं संस्कृतम् अध्येतुं शिक्षण कक्षानाम् आयोजनेन अतीव शोभनं कार्यं करोति। अभिप्रेरणार्थं च जनानां प्रेरणा सत्रम् आयोजति। एतद् अस्माकं मोदाय सर्वेषां श्रेयसे अस्ति। एतदर्थम् अहं संस्कृत संस्थानस्य सर्वान् अधिकारिणः, प्रशिक्षकान्, कार्यकर्तॄन्, अध्येतृजनान् च माङ्गलिकवचोभिः वर्धापयामि। तत्र भवद्भिः अयं जनः अपि अत्र वक्तव्यार्थं निमन्त्रितः, तदर्थमपि अहं नितरां प्रीतोऽस्मि। सम्प्रति अहम् अत्र उपस्थितेभ्यः सर्वेभ्यः समस्त संस्कृतानुरागिभ्यः, भारतीय संस्कृतेः डिम डिम घोषकर्तृभ्यः, गुणगण गरिष्ठेभ्यः, ज्ञान वरिष्ठेभ्यः, आयु वयो वरिष्ठेभ्यश्च महानुभावेभ्यः सविनम्रं प्रणामाञ्जलिं समर्पयामि। अत्र यैः यद्यत् प्रस्तुतं तत्र सर्वस्य उल्लेखः खलु कथं वा कुर्याम्, यतोहि तै यत्किमपि अत्र प्रस्तुतं तत् वस्तुतः तै मनसा अंतस्तलेन हृदयेन च प्रदत्तम् इति मया अनुभूतम्। अथ च श्वेता वर्णवाल महोदया याभिः अयं जनः अत्र विशेषतः आहूतः, ततश्च सञ्चालिका महोदया यैः अतीव शोभनरीत्या परम्परातः सञ्चालनं विधीयते, विशेषतश्च निदेशकाः श्रीवास्तव महोदयाः एतादृशम् अनुष्ठानम् अनुष्ठातुं मया भृशं श्लाघ्यन्ते, प्रशंस्यन्ते, अभिनन्द्यन्ते च। नमामि। अथ च अधुना यत् वक्तव्यस्य अस्माभिः प्रारम्भः करणीयः अस्ति तद् विषयः अस्ति प्रेरणाप्रदानम्। अहमत्र भवद्भ्यः कथयितुमिच्छामि यत् संस्कृतभाषा आवैदिककालात् साम्प्रतं यावत् यथावदेव प्रवहति। अत्रान्तरे नैकाः भाषाः मृतवन्तः, म्रियमाणाः च सन्ति। अद्यापि भारते नैकाः भाषा अध्येतॄणाम् अथवा भाष्यमाणानां जनानाम् अभावे म्रियमाणाः सन्ति। परं संस्कृतम् अद्यापि पठ्यते, लिख्यते, उच्चार्यते, अथ च एतादृशं सम्भाषण परम्परया अग्रे सार्यते। अस्य वैशिष्ट्यमस्ति संस्कृतस्य व्याकरणम्। यतोहि संस्कृत व्याकरणं तादृशं वैज्ञानिकमस्ति येन सर्वं यथावदेव निधीयते। यद्यपि संस्कृतस्य सूत्रात्मकता कश्चित् निन्द्यते अथवा आलोच्यते, परं तथा नास्ति। तेनैव अधुना यावत् वैदिककालात् एकैव भाषा वर्तते। ग्रीक लैटिन अपि अधुना
उच्चार्यमाणायाम् अथवा भाष्यमाणायां दशायां नैव वर्तेते, परं संस्कृतमस्ति। संस्कृते अधुनापि महाकाव्यानि रच्यन्ते। अस्य कारणमस्ति संस्कृतस्य व्याकरणं महर्षेः पाणिनेः योगदानम्। अस्तु, सम्प्रति यदि वयं पश्यामः, विश्वस्य ध्यानं सम्प्रति भारतं प्रति कथं समाकृष्टमस्ति, एतेषु प्रमुखं द्वयम् अत्र अहम् उपस्थापयामि। एकस्तु अस्ति योगः, अपरः अस्ति आयुर्वेदः। उभावपि संस्कृते निहितौ अस्ति न वा? संस्कृते अस्ति न? अथ प्रोच्यते अपि भारतस्य प्रतिष्ठिते संस्कृतं संस्कृतिस्तथा। अस्माकं पूर्वं संस्कृतं प्रोक्तं, यतोहि अस्माकं संस्कृति संस्कृते निहिता अस्ति। संस्कृतं विना संस्कृतेः कल्पना एव नैव अस्ति। अतएव सूक्तौ अपि प्रोक्तं कि संस्कृतिं संस्कृतिस्तथा। विगतेभ्यः कतिपय वर्षेभ्यः सम्पूर्णे विश्वे योग दिवसस्य समायोजनं प्रचलति। अस्य भारतस्य प्रतिष्ठायाः नूतन प्रतीकभूतो विषयो अस्ति। किमर्थं? संस्कृतेन। योगः कुतः उपलभ्यते? संस्कृतेन। अस्मिन्नेव उपक्रमे सद्यः पूर्वमेव अहम् अत्र भवद्भ्यः प्रतिपादयितुम् इच्छामि। संयुक्तराष्ट्रमञ्चेन भारतीयपरम्परायाः महत्त्वपूर्णम् अङ्गमस्ति कुम्भपर्व, यत् प्रयागराजे अथवा उज्जैन्यां क्वचित् अन्यत्र अनुष्ठीयते। तदपि विश्वस्य सर्वश्रेष्ठ धार्मिक परम्परात्वेन मान्यतां सन्नीता अस्ति। किमर्थं? यद्यपि अनुयायिनस्तु अन्येषां कथितानां धर्माणां सन्ति, परं सर्वश्रेष्ठ परंपरा संयुक्त राष्ट्रमंचेन अस्माकमेव इति प्रतिपादितं। वैश्विक रिक्तत्वेन तस्य नामाङ्कनं विहितम्। अत अनया वैश्विक मान्यतया अपि आधुनिके परिवेशे भारतीय संस्कृति, सभ्यता, परंपरा च न केवलं दैशिक ही एव अपितु वैदेशिक ही सर्वैरपि विद्वद्भिः मुक्तकण्ठतः अभिस्वीक्रियते। किमधिकं, भारतीय जीवनस्य तु अङ्गं प्रत्यङ्गं सर्वमपि संस्कृत साहित्य प्रतिपादित विषयैः सुवासितमस्ति। अधुनैव अस्माभिः अत्र दृष्टं, यैः किमपि कश्चिदपि प्रस्तवनं कृतं किमपि, तस्य प्रस्तवनात् पूर्वं वैरपि कश्चिदपि मङ्गलात्मकः श्लोकः प्रस्तुतः। एकः स्यात्, श्लोकद्वयं वा स्यात्। ऐसा परंपरा अस्ति न, अस्माभिः मङ्गलम् आकाङ्क्षते। अतः संस्कृतेन एव एषा परंपरा शिक्षिता। अस्माकं गौरवाणाम्, आदर्शानां, सनातन निधीनां च संरक्षकं वस्तुतः संस्कृतमेव अस्ति। संस्कृतं विना भारतस्य भारतीयता, राष्ट्रस्य राष्ट्रीयता वा कथं वा भवितुं शक्नोति? तत्तु कल्पितमपि न शक्यते। अतः भारतीयतायाः रक्षणार्थं संस्कृतं नूनमेव पठनीयमेव। सम्प्रति ये भाषा वैज्ञानिकाः सन्ति, भाषाध्ययनस्य या नूतना शाखा भाषा विज्ञानमस्ति, तत्रापि संस्कृतस्य एव मूलत्वं प्रतिपाद्यते। यतोहि संस्कृतं विना भाषा विज्ञानस्य उदयः एव नास्ति। संस्कृत भाषा वैज्ञानिकाः, आधुनिक भाषा वैज्ञानिकाः, आधुनिक भाषा शास्त्रिणः, भाषा कोविदाः एतत् सप्रसन्नं स्वीकुर्वन्ति यत् पाणिनेः उदयानन्तरमेव भाषा विज्ञानस्य प्रारम्भः, ततः पूर्वं क्वचित् न दृश्यते। तत्र उत्सत्त्वेन ते भाषा विज्ञानं गवेषयन्ति। तर्हि एतत्तु आधुनिकं विज्ञानं, तदपि संस्कृते निहितं। वस्तुतः अद्यतनः एषः व्याख्यानकार्यक्रमः छात्राणां, संस्कृतानुरागिणां, जनसामान्यानां च संस्कृतं प्रति अभिप्रेरणार्थमस्ति। संस्कृतस्य अध्ययनाय संस्कृतभाषायाः भाष्यमाणस्वरूपस्य स्थापनार्थं च अनुष्ठीयते। भाषा का अस्ति? भाषा तु सैव अस्ति न, या खलु भाष्यमाणा भवेत्। यदि मुखे मुखे भाषा नास्ति तर्हि तस्य लेखनेन, स्थापनेन को वा लाभः? लाभः तु भाष्यमाणस्वरूपे अस्ति। अतः संस्थानेन यद् विधीयते संस्कृतस्य भाष्यमाणस्वरूप स्थापनार्थं यद् यत्नः, यादृशः यज्ञानुष्ठानं विधीयते तद् वस्तुतः प्रशंसनीयम्। अत्र यै सर्वैरपि ये प्रशिक्षवः सन्ति अथवा प्रशिक्षकाः सन्ति, प्रशिक्षकास्तु सन्तु एव निपुणाः, परं ये प्रशिक्षुजनैः नैजम् अनुभवम् नैजः अनुभवः अत्र प्रस्तुतः, तदपि
अल्पम अल्पम विहाय सर्वमपि शोभनमासीत् संस्कृतं निहितं संस्कृतनिष्ठमासीत् ते अपि प्रशंसनीया सन्ति। अतः प्रशिक्षकैः अत्र एतद् ध्येयमस्ति यत् भारतीयभाषासु तिलेषु तैलमिव दुग्धमिव घृतमिव प्रच्छन्नतया विद्यमानानां संस्कृतशब्दानां व्युत्पत्तिमूलस्य प्रभावस्य च बोधनपूर्वकं छात्राणां संस्कृतप्रशिक्षूणां च मनस्सु संस्कृताध्ययनार्थं रुचिवर्धनं कुर्युः। महोदय बाय किमपि उच्यते वा? न महोदय। हाँ, एतत् अतोपि एतत् तु सर्वविदितं तथ्यमस्ति महोदय, बारं यही कथ्यते एव। ब्रह्माण्डस्य यदि सर्वाधिका सुघटिता परिष्कृता कालजयिनी इयम् अमृता भाषा अस्ति। अभिराज राजेन्द्र मिश्र महोदयेन तद् अहं स्मरामि, नमृता म्रियते न महरिष्यति वा इति तैः प्रोक्तं संस्कृतस्य विषये। अजरा अमरा इमे आधुनिकाः महाकवयः महर्षयः सन्ति। अतः ब्रह्माण्डस्य सुपरिष्कृता अस्ति भाषा एषा, कालजयिनी भाषा अस्ति। अन्याः भाषाः दैनन्दिनरीत्या म्रियमाणाः सन्ति, तेषां भाषी जनानाम् अभावे। अतः वस्तुतः संस्कृत वाङ्मयं भारतस्य वास्तविकम् अभिज्ञानम् अस्ति। अतः प्रोच्यते न कि बिना गीतां बिना वेदं विना गीतां विना रामायणं कथां विना कविं कालिदासं भारतं नहीं। भारतस्य वास्तविकम् अभिज्ञानं संस्कृतमस्ति। अधुना भारतस्य या प्रतिष्ठा विवर्धते तस्य कृते किमस्ति? योगः कुतः आगतः? संस्कृतादेव। अथ आयुर्वेदः कुतः आगतः? संस्कृतादेव। सम्प्रति अस्माकम् उत्थान संस्कृतस्य उत्थानकालः अस्ति। संस्कृतभाषा भारतस्य कृते अथवा समस्तस्य विश्वस्य कृते वरदानमस्ति, यच्च अध्येतृजनेभ्यः सर्वतः शोभनरीत्या एक प्रकारकं निर्भ्रान्तं रीत्या च ज्ञानं प्रदातुं सक्षमते। सम्भवतः एतस्याः भाषायाः अनेन दिव्यगुणत्वेन एव, केन दिव्यगुणत्वेन? अनेन एव वरदानस्वरूपत्वेन एव, अथवा निर्भान्ततया परिशुद्धता, एतादृशाः ये गुणाः सन्ति तैः दिव्यगुणैः एव एषा भाषा दिव्यभाषा अथवा देवभाषात्वेन व्यवह्रियते, देवभाषात्वेन अभिधीयते, अस्ति न वा? परन्तु यादृशं श्रेष्ठं स्थानं संस्कृतभाषाया प्राप्तव्यमासीत् भारते, तादृशं श्रेष्ठं स्थानम् अधुनापि न प्राप्यते। किमर्थम्? यतोहि अत्र जनानां निहितस्वार्थम् अस्ति, क्वचित् तेषां राजनीतिकरणमपि भवति। तद्विषये नाहं गन्तुम् इच्छामि। परं सम्प्रति यादृशः यत्नः संस्थानेन विधीयते तेन अहं विश्वसिमि यत् नूनमेव संस्कृतं तादृशं स्थानं, लोकप्रतिष्ठापरं स्थानं नूनमेव अवाप्स्यति। अस्यापि यदि नैव प्राप्तं तस्य नैकानि कारणानि सन्ति। तेषां कारणानां निदानम् एकमेव अस्ति, यत् जनेषु संस्कृतस्य प्रसारः भवेत्। जनाः स्वयमेव संस्कृतं प्रति आग्रहयुताः भवेयुः। यद् वयं संस्कृतं पठिष्यामः, संस्कृतं वदामः, संस्कृते निहितं ज्ञानं प्राप्स्यामः, तेनैव सर्वकारः अपि विवशी भविष्यति। अस्माभिः प्रोच्यते यत् सर्वकारेण नैव विधीयते। सर्वकारेण तु विधीयते, अधुना सञ्चाल्यते यत्र कुत्रापि किमपि, यथा अत्रैव पश्यन्तु। परं जनाः कथं सन्ति तत्र आग्रहयुता? अतः तेषां मनस्सु, जनानां मनस्सु संस्कृतस्य पुनः लोकप्रियतावर्धनम् अतीव आवश्यकमस्ति। मनीषिभिः, संस्कृतशास्त्रकारैः, रचनाकारैः, कविभिः तु नैजं भृशं योगदानं पुराकालादेव प्रदीयते, अधुनापि प्रदत्तमस्ति। वस्तुतः संस्कृतस्य भाष्यमाणस्वरूपस्य प्रतिष्ठापनस्य कार्यं सामान्यबुद्धिसाध्यं नास्ति। यद् वयम् एवमेव वदामः चलामः, न, सामान्यबुद्धिसाध्यं नास्ति। ये के अपि आगच्छन्ति तेषां कृते किमपि सहज परिश्रमेण न भविष्यति। तत्र किमपि प्रभावकरं, किमपि रचनात्मकं वा अपेक्षते तेभ्यः। किमस्ति अत्र? अतः अस्याः भाषाभागीरथ्याः
भाष्यमाणे स्वरूपे प्रवाहीकरणस्य कृते कठोर परिश्रमस्य आवश्यकता वर्तते यच्च अत्र भवद्भिः विधीयते संस्थानेन विधीयते अन्यानि अपि संस्थानानि अकादम्यः विश्वविद्यालयाः सन्ति परं तैः तादृश सक्रियतया नैव विधीयते यादृशं संस्थानेन विधीयते संस्थानस्य प्रति मासम् अथवा अहं तु तत्र आगतः आसं मेरठ मध्ये यदा कविसम्मेलनम् अजायत तदा अहं कवित्वेन तत्र छन्दप्रशिक्षणशालायामपि आगतः यदा अरविन्द तिवारी महाभागाः आसन् तत्र सञ्चालकाः अन्ये मन्ये कोरोना कालादनन्तरं तदा मया साक्षात् कृतमस्ति संस्थानस्य कार्यकलापाः वस्तुतः श्लाघ्याः कार्यकलापाः सन्ति अथ च विशेषतः अद्यत्वे संस्कृतभाषायाः प्रयोगस्य दक्षतायाः शास्त्रीयतायाश्च लोकप्रियतावर्धनार्थम् अतीव कठोर परिश्रमस्य आवश्यकता वर्तते केवलं सामान्यरीत्या इति कर्तव्यता साधनेन न भविष्यति यच्च साम्प्रतिकैः संस्कृतज्ञैः संस्कृतकथितैः विश्वविद्यालयैश्चापि तावता आधिक्येन कठोरेण न विधीयते इति अहं प्रतिभामि मया प्रोक्तमेव उत्तरप्रदेश संस्थानेन तु सम्यक् आचर्यते परं संस्थानमिदम् अतोपि कठिन परिश्रमेण सफलतापूर्वकं भाषायाः भाष्यमाण स्वरूप स्थापनार्थम् आभासीय माध्यमेन अन्तर्जालीय माध्यमेन च साक्षात् भौतिक माध्यमेन वा स्यात् अतोपि तीव्रतया कार्यं कर्तुं शक्नोति यतोहि अत्र जनबलं धनबलं कार्यबलं सर्वमपि अत्र अस्ति इति अहं मन्ये अत्र अथ च ये प्रशिक्षकाः प्रशिक्षुजनाश्च सन्ति ते अपि अवगताः सन्तु यत् केनापि लघुमार्गेण अथवा चातुर्येण अत्र आङ्ग्लभाषायां प्रोच्यते न क्लेवर्नेस् स्मार्ट्नेस् तथा न चलति अहं प्रत्ययिनी तथा न चलति कदापि संस्कृतस्य सम्भाषणं चातुर्येण न भवति मनसा हृदयेन कठोर परिश्रमेण च भवेत् अतः अश्रान्त परिश्रमेण शिक्षणं प्रशिक्षणम् अभ्यसनं च भवेत् तत्र मनसः सम्बन्धे गीतायां प्रोक्तं न वैराग्येण तु कौन्तेय किमस्ति अभ्यासेन च गृह्यते अभ्यासम् अपेक्षते अभ्यासेन एव भाषा गृह्यते रसरी आवत जावत ते शिल्पर पड़त निशान तद अपेक्षते कबीरेणापि प्रोक्तं संस्कृत शिक्षणस्य प्रमुखः सोपानः एव परिश्रमः अस्ति यद् अस्माभिः अत्र दृष्टं कियता परिश्रमेण अत्र अनुभव कथन कर्तृभिः प्रकथकैः स्वकीयं सर्वमपि अन्विष्य अत्र प्रस्तुतम् अथ च सञ्चालकैः एकं सूक्ष्मरीत्या किं किं चलति तद्विषये प्रोक्तं वस्तुतः एषः परिश्रमः अस्ति खलु एषः एव परिश्रमः अपेक्षते अनेनैव भारते पुनः संस्कृतस्य भाष्यमाणस्वरूपस्य प्रतिष्ठापना भवति अहं विश्वसामि भाषा पुस्तकस्था नास्ति भाषा अस्ति मुखस्था तदेव भाष्यमाणस्वरूपस्था तदेव अत्र अस्माभिः विधातुं यत्यते अतः एतत् कथने अहं नाल्पमपि संकोचामि यत् उत्तरप्रदेशसंस्थानेन संस्कृतस्य लोकभाषात्वेन प्रतिष्ठापन संदर्भे वस्तुतः अद्भुताः कीर्तिमत्ताः स्थापिताः सन्ति किम कोशीय प्रस्तराः कोशीय मील का पत्थर इति कथ्यते न कोशीय प्रस्तराः स्थापिताः सन्ति येन संस्कृत भाषा पुनः लोकमानसे प्रतिष्ठिता भवति अन्यत्र क्वचिदपि दृश्यते वा अधुना कोरोना कालादनन्तरम् एवम् आभासीय माध्यमेन क्वचित् कविसम्मेलनानि भवन्ति ते तु विदुषां विषयाः सन्ति परम् एवं जनानां जनसामान्यानां सर्वसाधारणानाम् एकत्रीकरणेन तत्र संवादस्य या शैली विकास्यते या भाष्यमाण स्वरूपस्य या शैली विकास्यते मया तु न दृष्टा अतः वस्तुतः एषा कृतिमत्ता संस्थानस्य एव अस्ति संस्थानस्य प्रशिक्षकैः प्रशिक्षुभिश्च अर्जिता अस्ति अतः संस्थानमपि आदेशं व्याप्नोति अत्र मन्ये लघुभारतस्य दर्शनमस्ति कुतः जनाः समागताः सन्ति अत्र चन्द्रकान्त महोदयानामपि दर्शनं जायते ते गुणगणगरिष्ठाः ज्ञानवरिष्ठाः सन्ति तेभ्यः अहं साक्षात् इतः एव प्रणमाञ्जलिं समर्पयामि यदि एकः छात्रः अपि एकवाक्यमपि संस्कृतेन लेखितुं वदितुं पठितुं बोद्धुं च प्रभवति
तर्हि अस्माकं तत् साफल्यमस्ति। यदि पठितुं लेखितुं वदितुं बोद्धुं च प्रभवति, न प्रभवति चेत् विश्वविद्यालय सञ्चालनेन को लाभः? सः संस्कृतं पठति, विश्वविद्यालये भूरि अङ्कैः उत्तीर्णः भवति, परं किं मुखे भाषा नास्ति, संस्कृतस्य भाष्यमाणं स्वरूपमेव न जानाति। परम् अत्र संस्थानतः ये योग्य प्रशिक्षकानां सान्निध्यम् अवाप्य सारल्येन संस्कृतं ब्रुवन्तो जनाः सम्प्रति एव मया दृष्टम्। एतत्तु अस्य कृतिमत्ता अस्ति एव संस्थानस्य। अतः वस्तुतः भाषाभ्यासरतानां प्रशिक्षकाणां च भाषायां प्रबलं नियन्त्रणम् अपेक्षते। यदा भवद्भिः किमपि प्रोच्यते तत्र नियन्त्रणं स्यात् भाषायां पूर्णरूपतया। शब्दैः सह क्रीडनम् अपेक्षते। पुनः पुनः अभ्यासेन तत् सम्भाव्यते, नो चेत् न सम्भवति। एकवारम् अधीतं पठितं लिखितं पुनः तत् कदापि न दृष्टं तर्हि कः लाभः? अतः संस्कृत प्रशिक्षण समये संस्कृतस्य प्रशिक्षणार्थं संस्कृत प्रशिक्षकैः केचन बिन्दवः अवधेयाः भवन्ति। अहं मन्ये यत् तत्र वाक्यानि लघूनि स्युः, सरलानि च स्युः। एकस्मिन् वाक्ये यदा अस्माभिः भाषायाः किम् औचित्यम्, अस्माकं थॉट कन्वे इति कथ्यते न, विचार सम्प्रेषणं तदस्ति। तद् विचार सम्प्रेषण प्रसंगे पूर्वं यद् किमपि प्रोच्यते तद्विषये एक प्रकारिकायाः एव वार्तायाः सूचनायाः वा उल्लेखः भवेत्। वाक्ये प्रयुक्ता सम्प्रेषणीया या वार्ता अस्ति, यः विचारः अस्ति अथवा या सूचना अस्ति सा सरलो सशक्तश्च भवेत्। या वार्ता, यः विचारः, यः भावः, या सूचना वा भवद्भिः सम्प्रेष्यते तद् साधारणायां भाष्यमाणायां भाषायां भवेत्, अथ च स्पष्टा भवेत्। किमर्थं? स्पष्टा नास्ति चेत् स श्रवणे रुचिमत्ता न भविष्यति। अन्येषां भविष्यति वा? अत्र यैः किमपि अशुद्धं वापि प्रयुक्तं, परं सरलं स्पष्टमासीत्, भावस्पष्टमासीत्, अतः मया श्रवणे आनन्दः अनुभूतः। यैः भवद्भिः अपि यथा किमपि यत्र प्रोक्तं तत्र आनन्दः न लभ्यते चेत् न श्रूयते। अतः स्पष्टता, लघुता, सरलता च अपेक्षते। अतः एकस्मिन् वाक्ये एकप्रकारकः एव भावः भवेत्, तेन अतोपि सरलता वर्धेत। वार्ता, विचारः, भावः, सूचना यत् किमपि अस्ति तत्र यदि न्यूनैः शब्दैः तस्य प्रकटीकरणं सम्भाव्यते चेत् न्यूनैः शब्दैः प्रकाटितं, नाधिकम् अपेक्षते। यदि तत्र कठोरशब्दानां प्रयोगापेक्षया तत्र सरलशब्दानां प्रयोगं भवेत्। एवं मन्ये न्यूनातिन्यूनाः शब्दाः प्रयुज्येरन्, येन संस्कृतसम्भाषणं सकलमपि देशं व्याप्तुं शक्नोति। नो चेत् संस्थानेषु अनुष्ठानस्य प्रकल्पत्वेन एव सिद्धेत। परम अधुना मया यद् अनुभूतं तद् वस्तुतः अद्भुतमस्ति। अथ यत्किमपि सम्प्रेषणीयमस्ति अस्माभिः, तद् भावादिकं भवेत्, विचारादिकं भवेत्, शोधपत्रादिक प्रस्तवनं भवेत्, अथवा सामान्यतया किमपि भवेत्, तत् किमस्ति तत् समग्रताबोधकं स्यात्। तत्र स्पष्टता एव समग्रताबोधकं भवति। यदि अस्माभिः किमपि प्रोच्यते तत्र समग्रताबोधकता नास्ति चेत् तस्य श्रवणे आनन्दः नायाति। अतः मया अस्य अनुष्ठानस्य आयोजनार्थं संस्थानस्य अधिकारिणः, संस्थानस्य ये प्रशिक्षकाः सन्ति ते सर्वेपि वस्तुतः वर्धाप्यन्ते। अहमत्र आकाशवाण्यां, दूरदर्शने अथवा स्वयमेव अत्र आमुखपटले, युवनालिकायां क्वचित् निजविचारान् प्रस्तौमि। तत्र विचारसम्प्रेषणे एते ये बिन्दवः मया प्रोक्त तस्य ध्यानम् आवश्यकमस्ति। यदि भवद्भिः एतदाचर्यते चेत् प्रशिक्षणम् अथवा संस्कृतभाषा अतोपि समृद्धतरा भविष्यति इत्यत्र नास्ति सन्देहः। सम्प्रति अहं नैजं वक्तव्यम् अत्रैव अवसाययामि। किमपि अन्यत् भवतां चर्चाविषयादिकम् अस्ति, प्रश्नाः सन्ति चेत् निमन्त्रन्ते चर्चार्थं। धन्यवादः। मम आह्वानार्थम् अहम् अकैतव कृतज्ञतां प्रकटयामि संस्थानं प्रति, अथ च अधिकारिणः प्रति। अत्र ये उपस्थिताः सन्ति विद्वांसः, तेभ्यः सर्वेभ्यः अपि नमो वाकं प्रशास्य वाणीम् अवसाययामि। नमो नमः। महोदयान् कश्चित् प्रश्नान्
काञ्चित् प्रश्नान् प्रष्टुम् इच्छन्ति चेत् प्रष्टुं शक्नुवन्ति। यस भवस्तु कश्चित् प्रश्नः अस्ति चेत् प्रष्टुं शक्नुवन्ति। आप में से कोई प्रश्न करना चाहते हैं तो कर्तुं शक्नुवन्ति। महोदय महोदय विना गीतां विना एतत् श्लोकं पुनः श्रावयतु। विना वेदं विना गीतां विना रामायणीं कथां विना कविं कालिदासं भारतं नहीं। भवान् स्वदूरवाणी अङ्कं ददातु। एवं दास्यामि 98 महोदय अहं किमपि प्रार्थये, एते तु न प्रार्थयन्ति किन्तु अहं प्रार्थये यत् एका लघु कविता भवेत् भवतः। एवं मया क्वचित् रचितमासीत्। अहं पद्यमेकमेव श्रावयामि, एका कविता अहं श्रावयामि। अत्र मदीया कविता तरुविषयिणी। अद्य प्रारम्भे एव भवद्भिः तरुविषये अत्र दर्शितं न। अस्मिन् पुस्तके प्रशासनेतर विद्यालयेषु एतत् पुस्तकं चलति। तत्र 4थ्यां कक्षायां प्रयुक्तमस्ति मदीया कविता पाठ्यक्रमत्वेन। अन्यत् एकम् अपरापि कविता क्वचित् प्रयुक्ता अस्ति। अथ च यद् वैदिक बोर्ड स्थापितमस्ति बाबा रामदेव महोदयेन, तैः अपि तत्र ये अध्यक्षाः सन्ति मदीयाः कविताः निमन्त्रिताः तत्र समावेशनार्थं। मया बालकविताः आधिक्येन विरच्यन्ते। क्वचित् समसामयिक्यः कविताः अपि विरच्यन्ते। एकं पद्यं तावत् श्रावयामि, समसामयिकमस्ति। भवतीनाम् आग्रहं निध्याय नहि मातरेव तोटक छन्दसि वर्तते। नहि मातरेव चलतास्ते शुभा अनुजे विनयस्तव भाति मृषा। यत् साम्प्रतं परितः दृश्यते तद् विषय अस्ति। नहि मातरेव चलतास्ते शुभा अनुजे विनयस्तव भाति मृषा स्वसुताञ्च कलङ्कयतीह पिता स्वसुताञ्च कलङ्कयतीह पिता वदरे जनते क्व गता शुचिता वदरे जनते क्व गता शुचिता। नमो नमः। महोदय अहं ज्ञातुम् इच्छामि कः छन्दः अस्ति? तोटक एवं वदतोटकमब्धिसकारयुतम्। धन्यवादः महोदय। अहं मम सम्बोधने षट् प्रश्नानि अपृच्छम्, कृपया मार्गदर्शनं कुरु। नमो नमः। भवद्भिः तत् पृष्टमासीत्। पुनः केषाञ्चित् प्रश्नानाम् उत्तरं मया गीतायां प्राप्तम् इति प्रोक्तं। तर्हि गीतायाः अध्ययनम् अग्रे भवति। समेषामपि प्रश्नानां निदानं। यतोहि विश्वस्य बृहत्तमः उत वा श्रेष्ठः प्राश्निकः आसीत् अर्जुनः। अर्जुनात् कश्चित् अपरः प्राश्निकः नास्ति श्रेष्ठः। अतः अर्जुनेन यतः सर्वाणि उत्तराणि प्राप्तानि तद् भवद्भिः अधीयते, ततः मन्ये सर्वमपि प्राप्तुं शक्यते। धन्यवाद महोदय। नमो नमः। नमो नमः। नमो नमः महोदय। अस्तु, नमामि। नमो नमः। अति गम्भीरचिन्तनेन अति सरल भाषया भ्यः प्रेरणादानं कृतवन्तः महोदय। अतः महोदयाः कोटिशः धन्यवादाः। पद्यं बहु शोभनम् आसीत्, मन्त्रमुग्धः कृतवान्। एवम् अहमेव धन्यवादी अस्मि। अस्तु, नमो नमः महोदय। हरि ओम्। अत्र अस्मत् समक्षे अत्र अस्माकं कार्यक्रमे समागताः चन्द्रकान्त दत्त शुक्ल महोदयानाम् उत्तर प्रदेश संस्कृत संस्थान पक्षतः स्वागतम् अभिनन्दनं वयं कुर्मः। इदानीं महोदयम् अहम् आह्वयामि यत् शब्दद्वये अस्माकं मार्गदर्शनं कुर्वन्तु इति। श्रीमन्तः चन्द्रकान्त दत्त शुक्ल महोदय।
सन्ति वा ते? कदाचित् हरि ओम् चन्द्रकान्तदत्तशुक्लमहोदयः अस्तु अस्तु व्यस्तः स्यात् महोदय। आमां गतवान्। अस्तु भगिनी भवती अग्रे कार्यक्रमं नयतु। अस्तु भ्राता धन्यवादः। अस्मिन्नेव क्रमे एकां पङ्क्तिं वक्तुम् इच्छामि। धन्या भारतभूरिशा धन्या अस्माकं परम्परा। अधुना सर्वेभ्यः समागतेभ्यः धन्यताम् आविष्कर्तुं भ्रातरं लक्ष्मीकान्त महोदयं सस्नेहं प्रार्थयामि। कृपया आगच्छन्तु। सर्वेषां कृते धन्यवादम् इति भवन्तः एव कुर्वन्तु। चैतन्यं सुमनं मनं मनमनं मानं मनं मानसं मायाजालधवं धवं धवधवं धावं धवं माधवं स्वासा सार सरं सरं सरसरं सारं सरं वासरं वैकुण्ठस्थ भवं भवं भव भवं भावं भवं संभवं। सर्वेभ्यः नमो नमः। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय स्तर संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन बौद्धिक सत्रं समाचर्यते। तस्य अंतर्गते आयोजिते कार्यक्रमेऽस्मिन् भवतां सर्वेषामपि हार्दं स्वागतम् अभिनन्दनं च। अद्य अस्माकं सौभाग्यं यत् संस्कृतस्य परमविद्वांसः अस्मन्मध्ये समागताः सन्ति। समाजे एका उक्ता अस्ति, यत्र न गच्छति रविः तत्र गच्छति कविः। तादृशाः युवकवयः अस्मन्मध्ये समागताः सन्ति। तावदहं समागतेभ्यः कार्यक्रमस्य अस्य मुख्यवक्तृभ्यः डॉक्टर युवराज भट्टराई महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। सत्रस्य प्रेरणादायकेभ्यः अस्मत् संरक्षकेभ्यः मान्य निदेशकेभ्यः श्रीमान विनय श्रीवास्तव महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। संस्थानेन सञ्चालितायाः समग्र संभाषण योजनायाः यः पर्यवेक्षकं करोति तस्मै योजना सर्वेक्षकेभ्यः श्रीमान भगवान सिंह महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। समग्रे प्रशिक्षणं येषां नेतृत्वे सम्पाद्यते तादृश प्रशिक्षण प्रमुखेभ्यः सुदिष्ट कुमार मिश्र महाभागेभ्यः हार्दं धन्यवादं विज्ञापयामि। योजना समन्वयने कक्षा प्रबंधने प्रशिक्षक प्रबंधने च निरंतरं निरतेभ्यः प्रशिक्षण समन्वयकेभ्यः श्रीमान धीरज मैठाणी महोदयेभ्यः श्री दिव्यरंजन महोदयेभ्यः सुश्री राधा शर्मा इति एतेभ्यः हार्दं धन्यवादं विज्ञापयामि। सत्र संचालने सहकृतभ्यः श्रीमान अमित सामवेदी महोदयेभ्यः श्वेता वर्णमाल महोदयाभ्यः सविता महोदयाभ्यः हार्दं धन्यवादं विज्ञापयामि। कार्यक्रमे मंगलाचरणं गीतकां प्रतिभा प्रदर्शनम् इति एतेषु भागं ग्रहणं ये कृतवन्तः तेभ्यः शिक्षार्थिभ्यः अन्येभ्यः उपस्थितेभ्यः योजनायाः अस्याः प्राणभूतेभ्यः शिक्षार्थिभ्यः अन्य सामाजिकेभ्यः च हार्दं धन्यवादं विज्ञापयामि। नमः संस्कृताय। नमो नमः। धन्यवाद पदत्रे अपि धन्यवादः। नमामि महोदय। अस्तु सत्रमिदं सम्पूर्तिं प्रति गच्छति। सत्रमिदं भवतां समागतानां समुपस्थित्या प्रतिभागिनां सहभागितया ज्येष्ठानां मार्गदर्शनेन शिक्षक बान्धवानां भगिनीनां च सहयोगेन सम्पन्नं। तावत् ध्येयवाक्याय अधुना अहं शान्तिमन्त्राय च ध्येयवाक्याय च श्रीमन्तम् अरुण महोदयम् आह्वयामि। अरुण महोदय। नमो नमः। सर्वेभ्यो नमो नमः। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी सदने सदने जन जन वदने
जयतु चिरं कल्याणी सत्यशील सौंदर्य समीरा ज्ञान जलागति सारा छल छल कल कल प्रवहतु दिशि दिशि पावन संस्कृत धारा पावन संस्कृत धारा। जयतु संस्कृतम जयतु भारतम। ओम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। सर्वेभ्यो नमो नमः। धन्यवादः। धन्यवादः सर्वेभ्यः। नमो नमः। गच्छामि तावत्। चलिष्यति भवन्तः सर्वे स्वकक्षां गत्वा यथा पूर्वस्मिन् समये भवन्तः कक्षां कुर्वन्तः आसन् तथैव कक्षां कुर्वन्तु स्वस्वकक्षायाम्। अस्तु, नमो नमः सर्वेभ्यः। सर्वेभ्यः धन्यवादः। पुनः एकं निवेदनं। हरि ओम। एकं निवेदनम् इतोपि रजिस्ट्रेशन लिंक अस्ति, पंजीकरण लिंक, तत् सर्वेपि प्रसारणं कुर्वन्तु। भवन्तः पठन्ति चेत् 5 जनान् इतोपि योजयन्तु। सर्वेषां पार्श्वे प्रशिक्षकाः प्रेषिष्यन्ते, तो भवन्तः तस्य सर्वस्य प्रसारणं कुर्वन्तु। अस्तु। अवश्यमेव। मिलामः। नमो नमः सर्वेभ्यः। नमो नमः सर्वेभ्यः। बहुत सुंदरमासीत् कार्यक्रमः।